व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य येषां सूत्राणां व्याख्यानं जायमानं विद्यते तानि सूत्राणि सन्ति न वशः श्रितं पाके प्यायः पी विभाषाश्वेः वः सम्प्रसारणम् अभ्यस्तस्य च एतेषां सूत्राणाम् अद्य व्याख्यानं भवति। प्रथमं सूत्रं वर्तते अद्य व्याख्यानाय नवशः। नवशः इति सूत्रविषये काशिकाकारः वदति, यतो हि पूर्वं काशिकादृष्ट्या विचारः भवति अनन्तरं भाष्यदृष्ट्या। अतः काशिकादृष्ट्या अत्र पूर्वं विचारः क्रियते। अत्र स्वपिष्यामि व्येयाम् इति सूत्रं नवशः इति प्राक् वर्तते। एतस्मिन् सूत्रे भाष्यग्रन्थः नास्ति इति कृत्वा तस्य व्याख्यानं भाष्ये न वर्तते। नवशः इत्यत्र तस्मात् सूत्रात् यङ् इत्यस्य अनुवर्तनं जायते। तेन वशधातोः यङि परतः सम्प्रसारणं न भवति इति एतस्य सूत्रस्य अर्थः सम्पद्यते। अत्र प्रयोगः उदाहरणत्वेन दत्तः वर्तते वावश्यते वावश्येते वावश्यन्ते। अत्र वशधातुः यङ् प्रत्ययः द्वित्वे वशवश ववश इत्यत्र सम्प्रसारणस्य सम्प्राप्ते अनेन सूत्रेण तस्य निषेधः भवति। अत्र दीर्घे सति वावश य इति भवति। वावश्य अत्र धातुसंज्ञायां जातायां तत्र लडादिकृते सति वावश्यते एकवचने द्विवचने बहुवचने च वावश्येते वावश्यन्ते इति रूपं चलति। अत्र यङि परे एव सम्प्रसारणस्य निषेधः अन्यत्र निषेधः न भवति। अतएव यङीति किम् उष्टः उशन्ति। उष्टः इत्यत्र वशधातुः प्रत्यये कृते सति उष्टः इति रूपं भवति। एवमेव वशधातुः वशकान्तौ इति धातुः वर्तते। अयं धातुः तत्र अदादिगणे पठितः वष्टि उष्टः उशन्ति इति रूपं चलति। तस्य उशन्ति इत्यत्र सम्प्रसारणं भवति। कथमिति तत्र यङ् परे नास्ति, अस्मादेतु अत्र सम्प्रसारणं जायते अन्ति इत्यस्य परे तस्य ङित्वात्। तो एवं विचारः अत्र काशिकाग्रन्थे एतस्य सूत्रस्य उपरि वर्तते। भाष्ये तावत् विचारः कीदृशः वयं विचारयामः। अत्र भाष्यकारः कथयति वशेः यङि प्रतिषेधः, अर्थात् वशधातोः यङ् प्रत्यये परे एव प्रतिषेधः भवति, अन्यत्र न भवति। अन्यथा सामान्येन नवशः इत्युक्ते तत्र कस्मादपि ङिति प्रत्यये कस्मिन्नपि ङिति प्रत्यये परे अत्र सम्प्रसारणं स्यात्, सम्प्रसारणं तत्र प्राप्तं स्यात्। तस्य बाधः अनेन सूत्रेण भवेन्नाम। किन्तु अत्र
भाष्यकारः कथयति वशेः यङि प्रतिषेध यङि प्रतिषेध अर्थात यङि एव प्रतिषेध नान्यत्र प्रतिषेध इत्यर्थः वशेर् यङि प्रतिषेधः वक्तव्यः सम्प्रसारणस्य वावश्यते इति तत्रापि उदाहरणं दत्तं वर्तते। प्रश्नः भवति यङि इत्युक्ते कस्य सम्प्रसारणं न भवेत् इति कृत्वा यङि इति कथितं भवता। उच्यते क्वमाभूत उष्टः उशन्ति इति भाष्ये प्रयोगः दत्तः। अत्र प्रश्नः भवति स तर्हि तथा प्रतिषेधो वक्तव्यः इत्यस्य किं तात्पर्यम्? यतो हि सूत्रे न वशः इत्येव उक्तं वर्तते, यङि इति कथनं तत्र नास्ति। अतः यङि प्रतिषेधो वक्तव्यः इति कथनस्य यत् तात्पर्यं तेन अत्र न वशो यङि इति सूत्रस्य स्वरूपं करणीयं भवेन्नाम। तद्दृष्ट्या अत्र प्रश्नः भवति स तर्हि तथा प्रतिषेधो वक्तव्यः। भाष्यकारः उत्तरति न वक्तव्यः। तर्हि पुनः प्रश्नः भवति यदा न वक्तव्यः अर्थात् यदा यङि इति न क्रियते तर्हि यङि परे सम्प्रसारणस्य प्रतिषेधः कथं भवितुमर्हेत् इति प्रश्नः तत्र जायते। यद्यपि अयं प्रश्नः तत्र उत्थापितः नास्ति किन्तु तात्पर्यतः प्रतीयते। अतएव भाष्यकारः अत्र कथयति यङीति वर्तते अर्थात् अत्र सूत्रे यङि इति ग्रहणस्य आवश्यकता नास्ति। अत्र स्वपि स्यामि व्येयाम यङि इति यत् सूत्रमित्यस्मात् सूत्रात् पूर्वं वर्तते तस्मात् सूत्रात् यङि इति अनुवर्तते। एवं तर्हि अन्वाचष्टे यङीति वर्तते। एवं अत्र उच्यते यङि इति इत्यस्यैव अनुवृत्तिर्भवति। नैतत् अन्वाख्येयम् अधिकाराः अनुवर्तन्ते इति। अत्र एतद् व्याख्यानं न करणीयम्। यत् स्वापेश्चङ् इत्यत्र यथा चङ् ग्रहणं कृतम् अत्रापि तथैव ग्रहणं कृतं स्यात्। अतः अत्र नैतद् अन्वाख्येयम् अधिकाराः अनुवर्तन्ते इति। एष एव न्यायः यदुत अधिकाराः अनुवर्तेरन्। नियमस्तु अयमेव यस्य अधिकारः भवतु तस्यैव अत्र अनुवृत्तिर्भवेन्नाम, किन्तु अत्र तथा न क्रियते। अत्र ङित्यनधिकारात् यङेव सम्बध्यते अनन्तरत्वात्। अनन्तरत्वात् इत्युक्ते अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इत्यस्य नियमस्य सत्वात्। अत्र अनन्तरम् अर्थात् स्वपि स्यामि व्येयाम यङ इत्यस्य अनन्तरम् एतत् सूत्रं पठितं न वशः इति। अतः अत्र यङ इति पदस्यैव अनुवृत्तिर्भवति, अन्यस्य कस्यचित् अधिकार प्राप्तस्य अनुवृत्तिरत्र न भवति इत्यस्य तात्पर्यम् अत्र जायते। तो एवं व्याख्यानं न वशः इति सूत्रस्य भगवता भाष्यकारेण अत्र विहितम्। अग्रे तावत् अपरं सूत्रं वर्तते व्याख्यानाय श्रितं पाके। यद्यपि नवशः इत्यस्य सूत्रस्य अनन्तरं चायः की स्फायः स्फी निष्ठायां स्त्यः प्रपूर्वस्य द्रवमूर्तिस्पर्शयोः शः प्रत्ययश्च विभाषाभ्यो पूर्वस्य एतानि सूत्राणि सन्ति। किन्तु एतेषु सूत्रेषु भाष्यग्रन्थः नास्ति इति कृत्वा एतेषां व्याख्यानं न क्रियते। अग्रे तत्र यत् सूत्रं यत्र भाष्यग्रन्थः वर्तते तत् सूत्रं वर्तते श्रितं पाके। श्रितं पाके इति सूत्रस्य विषये अत्र काशिकाकारः वदति अत्र विभाषा इत्यस्य अनुवृत्तिर्भवति। विभाषाभ्यव पूर्वस्य इत्यस्मात् सूत्रात् विभाषा इति अनुवर्तते। श्रितम् इत्यत्र श्रापाके इत्येतस्य धातोः ण्यन्तस्य अण्यन्तस्य च पाके अभिधेये तप्रत्यये परतः श्रीभावः निपात्यते विभाषा। श्रितं क्षीरं श्रितं हविः अर्थात तत्र श्रापाके इति धातुः वर्तते।
अत्र अयं धातुः ण्यन्तोऽपि गृह्यते अण्यन्तोऽपि गृह्यते। कदा यदा पाके विधे अर्थात पाकार्थे यदा वर्तमानः भवति तस्मात् श्रापाके धातुः यदा क्त प्रत्ययः तदा तस्य क्त प्रत्यय परे अत्र अनेन सूत्रेण श्रा इत्यस्य स्थाने संप्रसारणं विधाय श्री इति निपातनं भवति। तेन श्रीत इति रूपं जायते, किन्तु एतद् रूपम् अपि वैकल्पिकम् एव वर्तते। श्रीभावो निपात्यते विभाषा, तो श्रितं क्षीरं श्रितं हविः इति भवति। अत्र काशिकाकारः वदति व्यवस्थित विभाषा चेयम्, एषा विभाषा व्यवस्थिता वर्तते। तेन किं भवति, यदा अभिधेयं क्षीरं भवति हविर्वा भवति तदा श्रा इत्यस्य स्थाने श्री भावः भवति उक्त प्रत्यये परे। यदा किंचित अन्यत् अभिधेयं भवति तदा श्री भावः न भवति इति व्यवस्थित विभाषायाः स्वरूपं वर्तते। तेन श्रितं क्षीरं श्रितं हविः अत्र श्रा इत्यस्थाने श्री भावः भवति संप्रसारणे कृते सति निपातनादेव अत्र भवति संप्रसारणं, यतो श्रितं पाके इति सूत्रे निपातनात् अत्र श्रितम् इति स्वरूपम् अत्र दत्तं वर्तते। तत्स्वरूपं तस्य संप्रसारणे सत्ये भवति इति कृत्वा अत्र संप्रसारण प्रसंगे एतत् सूत्रं पठितमस्ति। किन्तु अन्यत्र यदा अत्र कर्मत्वेन क्षीरं वा हविर्वा अभिधेयं न भवति, किंचित् अन्यत् अभिधेयं भवति कर्मत्वेन, तदा तत्र श्रा इत्यस्थाने श्री इति भावः न भवति। यथा श्राणा यवागुः श्रपिता यवागुः। श्राणा यवागुः इति यद् रूपं वर्तते तत् अण्यन्तस्य रूपं वर्तते। श्रा धातुः अक्ता प्रत्यये तकारस्य नकारे कृते सति श्राणा यवागुः। अथ ण्यन्तस्य श्रपिता इति अत्र पुगागमः भवति ण्यन्ते, तत्र मितां ह्रस्वः इति अत्र ह्रस्वस्यते। शपयति शपयतः शपयन्ति, तस्य ता प्रत्यये स्त्रीत्वविवक्षायां श्रपिता इति रूपं जायते। यदापि बाह्ये प्रयोजके द्वितीय हणिच उत्पद्यते तदापि नेष्यते श्रपितं क्षीरं देवदत्तेन यज्ञदत्तेन। यदा बाह्य प्रयोजके द्वितीय हणिच उत्पद्यते, अर्थात यथा अत्र देवदत्तः अत्र एतस्य स्वरूपम् अर्थात ण्यद्वयं तत्र प्रेरणा भवति। यथा प्रेरणा वारद्वयं प्रेरणा जायते तदा उच्यते तद्विषये एतत् कथनं वर्तते। यतो हि तत् किमस्ति, अत्र श्रापाके इति धातुः यः वर्तते सः कथयामि तावत् तत्र श्रा धातुः अत्र भ्वादिगणेऽपि वर्तते अथ च अन्यत्रापि वर्तते। भ्वादिगणे तावत् श्रापाके इति अत्र सिद्धान्तकौमुदीकारः कथयति श्रापाकीति श्रै इति कृतात्वस्य श्रा इति अदादिकस्य च सामान्येन अनुकरणम् अत्र मित् प्रकरणे एतद् दत्तं वर्तते। मुख्यतया श्रा धातुः यः पठितः वर्तते सः अदादिगणे पठितः वर्तते। तत्र अदादिगणे अत्र
एतस्य यद्रूपमस्ति तत्र एवं भूतः विचारः अत्र कृतः वर्तते यत् अत्र रूपं भवति श्राति श्रातः श्रान्ति इति एवं रूपं तस्य प्रचलति श्रापाक इत्यस्य श्राति श्रातः श्रान्ति इति एवं रूपेण। किन्तु यदा तो देवदत्तः ओदनं श्राति तम यज्ञदत्तः प्रेरयति इति यज्ञदत्तेन देवदत्तम ओदनं श्रपयति यज्ञदत्तं च विष्णुदत्तः प्रेरयति इति विष्णुदत्तः यज्ञदत्तेन देवदत्तेन ओदनं श्रपयति इति एवं रूपेण स्वरूपं जायते एतस्य। अतएव यदापि बाह्ये प्रयोजके द्वितीयः णिच् उत्पद्यते तदा नेष्यते तदा क्षीर इत्यवस्थायामाद्य यद्यपि उदाहरणम् अस्माभिः ओदनम् इत्यस्य दत्तं वर्तते किन्तु यदा क्षीरम् एव तत्र क्रमत्वेन कथितं स्यात् तो एवं भूते प्रयोगे अत्र श्रपितं क्षीरं देवदत्तेन यज्ञदत्तेन इत्येव स्वरूपं भवति तत्रापि श्रीभावः नेष्यते इति कथनस्य आशयः। अर्थात् यदा श्रापाके इति धातुः ण्यन्तो वा अण्यन्तो वा सामान्येन भवति तदा श्रितं क्षीरं श्रितं हविः इति जायते ण्यन्तावस्थायामपि अण्यन्तावस्थायामपि। किन्तु यदा बाह्ये प्रयोजके द्वितीयः णिच् पद्यते तदा न भवति तदा तु श्रपितं क्षीरं देवदत्तेन यज्ञदत्तेन इत्येव जायते। अत्र श्राधातुः अकर्मकः वर्तते तो श्रातिः अयम् अकर्मकः कर्मकर्तृविषयस्य पचेः अर्थे वर्तते कर्मकर्तृविषयस्य पचेः अर्थे वर्तते सण्यन्तोऽपि प्राकृतं पच्यर्थमाह ऋण्यन्तोऽपि प्राकृतं पच्यर्थं कथयति तदत्र द्वयोरपि श्रितम् इति इष्यते श्रितं क्षीरं स्वयमेव श्रितं क्षीरं देवदत्तेन। तात्पर्यं किमस्ति कर्मकर्तृप्रक्रियायामपि अत्र श्रा इत्यस्य स्थाने श्री इति भावः भवति श्रितं क्षीरं स्वयमेव एवं रूपेण। सामान्येन एकस्मिन् प्रेरणायामपि भवति तत्र एकस्यां प्रेरणायामपि तत्र श्रितं क्षीरं देवदत्तेन इत्युक्तं वर्तते। अर्थात् द्वितीये णिचि अत्र श्राधातोः श्रीभावः न भवति किन्तु कर्मकर्तृप्रक्रियायां भवति एकस्मिन् णिच् प्रयोगेऽपि भवति यथा अत्र उक्तं श्रितं क्षीरं देवदत्तेन इति। अत्र पाकग्रहणं निपातन विषय प्रदर्शनार्थनम् एव वर्तते तन्निपातनं तत्र क्षीरे हविषि वा अत्र कर्मत्वेन विवक्षिते भवति अन्यत्र न भवति इति एवं रूपेण अत्र व्याख्यानं काशिकाकारेण विहितम्। अधुना वयं भाष्यदृष्ट्या विचारेमः भाष्ये कीदृशः विचारः तस्मिन् सूत्रे समायातः। यद्यपि सामान्येन ज्ञातव्यं वर्तते यद भाष्य विषयः एव काशिकाकारेण संक्षेपेण व्याख्यायते तथापि भाष्ये कीदृशः विचारः इति जिज्ञासा तु भवत्येव सर्वेषां विदुषां मनसि उच्यते। किं निपात्यते श्राश्रप्योः श्रीभावः अर्थात श्र इति अण्यन्तः यः धातुः अथ च श्रपि इति ण्यन्तः यः धातुः उभयोः स्थाने श्रीभावः निपात्यते। अर्थात तत्र श्र धातोः यदक्ता प्रत्ययः कर्मणि यक्ता प्रत्ययः भवति तदा अत्र श्रीभावः भवति। एवमेव यदा ण्यन्तात् कर्मणि
अत्रक्ता प्रत्ययः तदापि श्रीभाव भवति। अतएव भाष्यकारः कथयति श्राश्रप्यो श्रीभावः, श्राश्रप्यो श्रीभावः निपात्यते। तत्र कस्मिन् कर्मणि विवक्षिते विभाष्यते निपात्यते उच्यते क्षीर हविषोरिति वक्तव्यम्। अर्थात् क्षीरं कर्म हविः कर्म यदा विवक्षितं भवति तदा तत्र श्रा इत्यस्य स्थाने श्रपि इति स्थाने श्री इति निपातनं भवति। श्रितं क्षीरं श्रितं हविः। अत्र प्रश्नः भवति, अत्र श्रा पाके इत्येव सूत्रं भवतु नाम, या श्रा ते पाके संप्रसारण इत्या वा किमपि स्यात्। यथा संप्रसारणे तस्य अनुवृत्तिर्भवत्येव। अत्र श्रितं पाके इति निपातनात् श्रीभावः कथं कृतः इति प्रश्नः कश्चन उदेति मनसि। तत्र कारणम् इत्थं वर्तते, यतोहि श्रा धातुः यदा अण्यन्तः भवति तदा तु संप्रसारणे सति श्री इति रूपं जायेत, न काचन बाधा। किन्तु यदा ण्यन्तत्वेन श्रपि इति स्वरूपं तस्य भवति तदा संप्रसारणे श्रति तत्र श्रीपि इति रूपं स्यात्। तेन श्रीपितः या श्रीपितं हविः इति रूपं स्यात्, श्रितं हविः इति रूपं न स्यात् इति कृत्वा अत्र श्रितं पाके एव रूपेण निपातनात् तत्र संप्रसारणात् स्वरूपं विहितमत्र सूत्रकारेण। तस्यैव समर्थनम् अत्र भगवता भाष्यकारेण कृतम्। अतएव यत्र हविः वा क्षीरं वा कर्मत्वेन विवक्षितं न भवति तत्र श्रा श्रपि इत्यनयोः स्थाने श्रीभावः न भवति प्रत्यये परे। तेन श्राणा यवागुः श्रपिता यवागुः इति रूपम् अत्र दत्तं वर्तते। अत्र कैयट ग्रन्थः विचारणीयः वर्तते। कैयटः कथयति श्रापाके इति अदादौ पठ्यते, श्रै पाके इति भ्वादौ, घटादिषु मित्वार्थं श्रापाके इति पठ्यते भ्वादिगणे। श्रातिश्च कर्तृकर्म विषयस्य पचेरर्थे पच्यमान कर्तृक व्यापारे वर्तते। श्रा धातुः कर्मकर्तृ विषयस्य पचेः अर्थे पच्यमान कर्तृक व्यापारार्थे वर्तते। ततः पक्तृव्यापारे णिज उत्पद्यते। ततश्च पचतीति यः अर्थः स एव श्रपयति इत्यस्यापि अर्थः भवति। अर्थात् तत्र ण्यन्तार्थः न गम्यते तत्र कर्मकर्तृ विषये। तत्र यदा श्रातेः अक्तः प्रत्यय उत्पद्यते तदा अकर्मकत्वात् अत्र कर्तरि भवति। श्रिपेस्तु कर्मणि भवति। श्रितं क्षीरं स्वयमेव, श्रितं क्षीरं देवदत्तेन एवं रूपेण अत्र प्रयोगद्वयं भवति इति एतस्य कथनस्य आशयः इति कैयटः प्रतिपादयति। अग्रे तावत् वार्तिकं वर्तते। अत्र श्रपेः श्रितमन्यत्र हेतोः, श्रपेः श्रितम् अन्यत्र हेतोः इति वक्तव्यम्। अन्यत्र इत्युक्ते अन्यत्र अर्थात् द्वितीये हेतौ विवक्षिते, यथा अस्माभिः पूर्वं कथितमासीत्। देवदत्तेन क्षीरं श्रपितं तम यज्ञदत्तः प्रेरयति इति यज्ञदत्तेन देवदत्तेन क्षीरं श्रपितम्। अथवा एवं वक्तुं शक्यते क्षीरं श्रितं देवदत्तेन तम यज्ञदत्तः प्रेरयति इति यज्ञदत्तेन देवदत्तेन क्षीरं श्रपितम्। तो एवं रूपेण अत्र द्वितीयस्य हेतोः अत्र सत्वात्
अत्र श्रपितम इत्यत्र श्रपि इत्यस्थाने श्री भावः न भवति, अतएव अत्र शपे श्रितम अन्यत्र अन्यत्र अर्थात् द्वितीये हेतौ सति, प्रथमे हेतौ तु भवितुमर्हति, द्वितीये हेतौ न भवति इति एतस्य तात्पर्यम्। अतएव एतस्य व्याख्यानं कुर्वन् कैयटः कथयति हेतु शब्देन प्रयोजकस्य हेतोः व्यापारः अत्र विवक्षितः, प्रेषणादिलक्षणः उपचारात् उच्यते, तेन पक्तुः यः प्रयोजकः तदीये व्यापारे पच प्रकृति णिज वाच्ये श्रपयतेः उत्पन्नस्य णिचः अभिधेये क्षीरहविषोरपि श्रितम् इति प्रयोगः न भवति, किन्तु श्रपितम् इत्येव भवति। तत्र श्राश्रप्योः इति वचनाद् आद्य पक्तृलक्षण प्रयोज व्यापारांगीकरणात् अन्यत्र हेतुः इत्यनेन पाचयितृलक्षण प्रयोजक व्यापारस्य निषेधः सामर्थ्यात् अत्र निश्चीयते। तो एतच्च पाक ग्रहणादेव लभ्यते, अर्थात पाके अर्थे भवति। द्विविधा हि पाकः विकृति लक्षणः विक्लेदना लक्षणश्च। पाकः द्विविधा भवति। कथं विक्लिति लक्षणः विक्लेदना लक्षणः। पाचयित्री व्यापारे बीजकृते पाचना लक्षणः अर्थः प्राधान्येन अभिधीयते, न तु पाक लक्षणः, अतः अत्र निपातनं न भवति इति कृत्वा तस्य निषेधः क्रियते। तो एवं रूपेण अत्र अतीव सूक्ष्म विचारः अत्र संजातः वर्तते। तो एतदेव अयमेव विचारः अत्र भाष्ये वर्तते तस्मिन् सूत्रे। अग्रे तावत् सूत्रं वर्तते विचाराय प्यायः पी इति सूत्रं वर्तते। अत्रापि विभाषा ग्रहणस्य अनुवर्तनं भवति पूर्वसूत्रादेव, विभाषा अभ्यवपूर्वस्य इत्यस्मात् सूत्रात्। अत्र प्यायः इत्यनेन ओप्यायी वृद्धौ इत्यस्य धातोर अत्र ग्रहणं भवति। तो ओप्यायी वृद्धौ इत्यस्य धातोः निष्ठायां विकल्पेन पी भावः भवति, अर्थात् पी इति आदेशः भवति। अत्र तत्र प्रयोगः अत्र दत्तः वर्तते, पीनं मुखं, पीनौ बाहु, पीनम् उरः, एतानि उदाहरणानि दत्तानि सन्ति। अत्र ओप्यायि इति ओप्यायि इत्यत्र ओ इत्यस्य लोपः भवति, प्यायो इति भवति। अत्र रक्ता प्रत्ययः, अत्र रक्ता प्रत्यय कृते सति कृत्वा तत्र संप्रसारणे सति इत्यापि पी इति स्वरूपं स्यात्, किन्तु पीयो इति रूपं स्यात्। केवलं पी इति रूपं स्यात् संप्रसारणे सत्यपि इति कृत्वा अत्र पी भावः निपातात् क्रियते। तेन पीत इति भवति तकारस्य नत्वे कृते सति अत्र पीनं मुखं, पीनौ बाहु, पीनम् उरः एवं रूपेण एतस्य स्वरूपम् अत्र जायते। अत्र इयमपि व्यवस्थित विभाषैव, अर्थात् अत्रापि या विभाषा वर्तते सापि विभाषा व्यवस्थित विभाषा वर्तते। तेन अनुपसर्गस्य नित्यं भवति, सोपसर्गस्य तु नैव भवति। यदा अनुपसर्गः भवति तत्र प्याय धातुः, तदा तत्र ता प्रत्यय कृते तत्र पी भावः नित्यं भवति। तेन पीनं मुखं, पीनौ बाहु, पीनम् उरः इति प्रयोगाः दत्ताः सन्ति। किन्तु स एव प्यायी धातुः यदा सोपसर्गः भवति तदा तत्र नैव जायते। तत्र तु आप्यायनश्चन्द्रमाः एवं रूपम् अत्र दत्तं वर्तते। रक्ता प्रत्यावर्तस्य तस्य नकारदेशः भवति, किन्तु अत्र प्यायः पी भावः न भवति। आङ् पूर्वस्य अन्धूधसोर्भवत्येव, किन्तु आङ् पूर्वः यः प्यायी धातुः तत्र कर्मत्वेन विवक्षा अन्धुः भवति, ऊधः वा भवति, तदा तत्र प्यायः पी भावः भवति। अतएव आङ् पूर्वस्यान्धू
धसोर्भवत्येव आंग पूर्वस्य अन्धुधसोः अर्थात अन्धुधसोः कर्मणोः विवक्षितोः सतोः अत्र प्याय धातोः पी भाव भवति इति तात्पर्यम्। तेन आपीनः अन्धुः आपीनम् ऊधः एवं रूपेण अत्र प्रयोगद्वयं दत्तं वर्तते। साम्प्रतं वयं विचारयामः अत्र भाष्यदृष्ट्या इति सूत्रविषये। तत्र भाष्यकारः वदति आङ् पूर्वादन्धूधसोः आङ् पूर्वात् अत्र प्याय धातोः अत्र पी भावः भवति युक्ता प्रत्यय कृते सति यदा अन्धु उधस इत्यनयोः इत्येतौ कर्मत्वेन विवक्षितौ स्तः तेन आपीनः अन्धुः आपीनम् ऊधः इति एतस्य व्याख्यानं तु जातमेव काशिका व्याख्यान समये अत्र अधिकं न कथनीयं वर्तते। किन्तु अग्रे यः विचारः सः विचारणीयः अस्ति। कथं भूतः विचारः? प्रश्नः भवति किं प्रयोजनम् अत्र एवं स्वरूपम् अत्र दत्तं वर्तते। भाष्यकारः कथयति नियमार्थम्। कथं भूतः नियमः भवति इति प्रश्नः जायते। उच्यते आङ् पूर्वात् प्यायी धातोः पी भावः भवेत् चेत् तर्हि अन्धूधसोरेव अर्थात आङ् पूर्वकात् प्यायी धातोः त प्रत्यये कृते सति पी भावः तदैव भवति यदा कर्मत्वेन अन्धूधसौ एतौ विवक्षितौ स्तः। तेन किमायातम् अनेन नियमेन तत्र धसोः तत्र अन्यत्र कस्मिंश्चित् कर्मत्वेन विवक्षिते तत्र न भवति। क्वमाभूत् आप्यायनश्चन्द्रमाः अत्र दत्तं वर्तते। तेन अत्र आप्यायनः भवति आपीनः चन्द्रमः इति न भवति। अथवा अत्र उभयतो नियमश्चायं द्रष्टव्यः। आङ् पूर्वादेव अन्धूधसोः अथवा अन्धुधसोरेव आङ् पूर्वात् आङ् पूर्वादेव अन्धुधसोः कर्मणोः विवक्षिता आङ् पूर्वादेव प्यायः पी भावः भवति अथवा अन्धुधसोः कर्मणोः एव आङ् पूर्वात् प्यायः तत्र पी भावः भवति। तेन किमायातम् तत्र आङ् पूर्वादेव अन्धुधसोः इत्युक्ते आङ् व्यतिरिक्तस्य अन्यस्य उपसर्गस्य तत्र सत्वात् अत्र प्यायः पी भावः न भवति। यथा प्रप्यायनोऽन्धुः अत्र प्र इति उपसर्गः वर्तते आङ् इति उपसर्गः न वर्तते। एतस्य नियमसत्वात् प्रप्यानो अन्धुः प्रप्यानम् ऊधः अत्र न भवति। तो आङ् पूर्वाच्चैष नियमः द्रष्टव्यः। भवति हि पीनं पुण्यं पीनाः संवट्यः सलक्षण पीनमुखी कन्या एतानि कथं भवति? अतः आङ् पूर्वाच्चैव इत्येव नियमः कल्पनीयः। अर्थात आङ् पूर्वादेव प्यायः पी भवति अयं नियमः तु करणीयः। किन्तु अन्धुधसोरेव आङ् पूर्वात् पी भावः भवति प्यायः इति कल्पना न करणीया। किमर्थम्? यतोहि यदा तत्र अन्धुधसोरेव आङ् पूर्वात् पी भावः भवति प्यायः इति कल्पना क्रियते इति नियमः वा क्रियते तर्हि पीनं पुण्यं पीनः संवट्यः श्लक्षण पीनमुखी करोति मुखी कन्या अत्र न भवितुमर्हति।
कथमिति अत्र तु पुण्यम इति कर्मत्वेन विवक्षितं संबट्ट्यः विवक्षितः कन्या विवक्षिता इति अत्र एवं रूपेण न भवितुमर्हति। अतः अत्र यत् वार्तिकं भवति क्षीरहविषोरिति वक्तव्यम्। अनन्तरं वार्तिकं भवति शपे क्षम्यतां तत्र आङ्पूर्वादन्धूधसोः। अत्र आङ्पूर्वात् एव प्यायः पी भावः भवति इति नियमः अत्र कल्पनीयः। अत्र अन्धूधसोरेव आङ्पूर्वात् प्यायः पी भावः भवति इति नियमः न कल्पनीयः इत्येवं रूपेण अत्र विचारः भगवता भाष्यकारेण सुनिश्चितः। कैयटः अपि तस्मिन् विषये कथयति आङ्गाश्रयणेन नियमद्वय विधानात् केवलस्य सर्वत्र पी भावः भवति इति कथयति। तत्र एतस्य तत्र भिन्नः विचारः अत्र भवति। आङ्गाश्रयणेन नियमद्वय विधानात् अर्थात आंग पूर्वकादेव प्यायः पी भावः भवति अन्धूधसोः इति विषये। तेन यदा अनुपसर्गः प्यायी धातुः भवति तत्र सर्वत्र पी भावः भवति। अतएव अत्र आंग पूर्वादेव अन्धूधसो इत्यनेन नियमेन तुल्य जातीयत्वात् उपसर्गान्तरं निवार्यते न तु केवलं प्यायतिः। तात्पर्यं किमस्ति अनेन आयातं सामान्य रूपेण पीनम इति प्रयोगः सर्वत्र भवति किन्तु सोपसर्गात् केवलम् आङ् पूर्वादेव तत्रापि अन्धुधुसो विषये एव भवति अन्यत्र न भवति इति सम्यक्तया अत्र काशिकाकार क्षम्यतां कैयटः एतस्य विषये अत्र प्रतिपादितवान्। नियमस्य या चर्चा सा चर्चा केवलम् आङ् पूर्वादेव अन्धुधसोः अयमेव नियमः अत्र करणीयः, अन्यत्र नियमः न भवति। तेन सामान्य रूपेण अनुपसर्गात् पीनं पुण्यं पीना संबट्ट्या लक्षण पीनमुखी कन्या इत्यादि एवं भूतः प्रयोगः सिद्ध्यन्ति। अत्र कश्चन विचारः अत्र नागेशभट्टस्यापि वर्तते। सः अत्र कथयति यत् कैयटस्य यत् कथनं वर्तते यत् कैयटस्य कथन आङ्गाश्रयणे नियमद्वयाश्रयणात् केवल सर्वत्र पी भावः आङ् पूर्वादे अन्धुधस इत्यनेन नियमेन तुल्य जातीयत उपसर्गान्तरो निवर्तते न तु केवल प्यायतिः। अत्र एतद्विषये कथयति अन्धूधसोस्तु केवलात् भवति इत्यत्र न मानम्। एवञ्च कैयटश्चिन्त्यः अत्र यद्यपि तत्र आङ् पूर्वादेव अन्धूधसोः इति नियमेन तुल्य जातीयत्वात् उपसर्गान्तरं निवार्यते। तो उपसर्गान्तरं निवार्यते अर्थात आङ् पूर्वादेव अन्धूधसोः ग्रहण विषये अर्थात कर्मत्वेन विवक्षितोः अन्धूधसोः आङ् पूर्वादेव पी भावः भवति केवलात् न भवति इति कथनस्य आशयः सिद्ध्यति। तत्र विषये नागेशः कथयति तद्व्याख्याने पीनः अन्धु इत्यादि साधुत्वं लभ्यते न च तत्र मानमस्ति। अर्थात अन्धूधसोः विषये तत्र आङ् पूर्वादेव भवति केवलात् प्याधातोः उक्ता प्रत्यये अन्धुसि तत्र अन्धौ विवक्षिते अथवा तत्र उधसि विवक्षिते कर्मत्वेन तत्र न भवति प्यायः पी भावः। अर्थात् सामान्येन केवलस्य प्यायः धातुः तत्र प्रयोगः एव न भवति। आङ् पूर्वकस्यैव प्याय धातोः उक्तान्तस्य तत्र प्रयोगः भवति इति नागेशस्य आशयः अनेन ज्ञायते। तो इत्थम् एतस्य सूत्रस्य व्याख्यानं जायते। अग्रे तावत् सूत्रं वर्तते विभाषा श्वेः इति वर्तते। विभाषा श्वेः इति सूत्र विषये तत्र प्रतिपादयति
काशिकाकारः लिङ् इति वर्तते, संप्रसारणम् इति च। लिट् यङोः अर्थात लिट् लकारस्य यङ् इत्यस्य च अत्र अनुवर्तनं भवति, संप्रसारणम् इत्यस्यापि अनुवर्तनं भवति। तेन लिट् यङ् च श्वयतेः धातोः विभाषा संप्रसारणं भवति इत्यर्थः। लिट् परे यङ् परे च श्वी धातोः विकल्पेन संप्रसारणं भवति। अत्र यतोहि यदुक्तम् अत्र लिट् यङोः इति वर्तते, यतोहि विभाषा श्वे इत्यस्मात् सूत्रात् प्राक् लिट् यङोश्च इति सूत्रमेव वर्तते, तत्सूत्रं सम्पूर्णम् अत्र अनुवर्तते। तेन लिटि श्वी इत्यत्र संप्रसारणे सति सुषाव शिश्वाय इति रूपं भवति। यदा संप्रसारणं भवति तदा शुषाव इति, यदा संप्रसारणं न जायते तदा शिश्वाय इति भवति। एवं शुशुवतु शिश्वीयतुः इति रूपम्। यङि सोषूयते सति संप्रसारणे, संप्रसारणभावे शेष्वीयते इति भवति। तदत्र यङि संप्रसारणं तत्र अप्राप्तविभाषा विधीयते, अर्थात यङ् विषये एषा विभाषा अप्राप्तविभाषा वर्तते। अर्थो यत्र संप्रसारणं केनापि अन्येन सूत्रेण प्राप्तमेव नासीत्। लिटि तु किति यजादित्वात् नित्यं प्राप्तम्, लिटि परे तु यजादित्वात् अत्र नित्यं प्राप्तम् आसीत्, अतः तत्र प्राप्त विभाषा वर्तते। तो तत्र सर्वत्र विकल्पः भवति इति एषा उभयत्र विभाषा, विभाषा श्वे इति उभयत्र विभाषा वर्तते। यदा च धातुर्न भवति तदा लिट्यभ्यासस्योभयेषाम् इति अभ्यासस्यापि न भवति। यदा च धातुर्न भवति अर्थात एतस्य धातुः यदा न भवति सम्राट लिट्यभ्यासयोषाम् इति अभ्यासस्यापि तत्र संप्रसारणं भवति। अर्थात पक्षे तादृशम् एव रूपम् असंप्रसारणमेव तिष्ठति, तत्र केनचित् अन्येन तत्र संप्रसारणं भवति इति तात्पर्यम् आयाति एतस्य सूत्रस्य व्याख्यान विषये। वयं पश्यामस्तावत् भाष्यग्रन्थं, भाष्य कीदृशः विचारः। भाष्यकारः कथयति श्वेर्लिट्यभ्यास लक्षण प्रतिषेधः, अर्थात श्वे धातोः विभाषा श्वे इति सूत्रेण लिट् यङि च परे संप्रसारणं भवति विकल्पेन। पक्षे लिट्यभ्यासस्य इति सूत्रेण प्राप्तं यत् संप्रसारणं तस्य प्रतिषेधः वक्तव्यः। श्वेर्लिट्यभ्यास लक्षणं संप्रसारणं नित्यं प्राप्नोति, तस्य प्रतिषेधः वक्तव्यः। तेन शिष्ययतु शिश्वीयुः इति रूपं तत्र भवति। किमुच्यते अभ्यास लक्षणस्येति, न पुनः किंचित् लक्षणस्यापि। केवलं अभ्यास लक्षणस्यैव प्रतिषेधः भवति, अन्य लक्षणस्य प्रतिषेधः न भवति। किल लक्षणमपि नित्यम् अत्र प्राप्नोति, तो किल लक्षणमपि नित्यम् अत्र प्राप्नोति, अर्थात ङिति परे किति परे च संप्रसारणं प्राप्नोति। तो अभ्यास लक्षणस्य अत्र प्रतिषेधः, कित लक्षणस्य प्रतिषेधः नास्ति। कित लक्षणमपि नित्यम् अत्र प्राप्नोति। कित लक्षणं श्वयति लक्षणं बाधिष्यते। कित लक्षणं यत् संप्रसारणं तत्र श्वयति लक्षणम् अर्थात विभाषा श्वे इति सूत्रेण प्राप्तं यत् तस्य बाधनं करोति। यथैव तर्हि किल लक्षणं श्वयति लक्षणं बाधते एवं अभ्यास लक्षणमपि बाधेत। यथैव किल लक्षणं श्वयति लक्षणं बाधते एवं अभ्यास लक्षणमपि बाधयेत्। तदर्थम एतत् सूत्रं वर्तते विभाष तत्र अभ्यास लक्षणस्य बाधकं न भवति। न ब्रूमः अबाधत्वात् श्वयति लक्षणं किल लक्षणं बाधिष्यते, किं तर्हि परत्वात् बाधिष्यते। तो श्वयति लक्षणस्य अवकाशः पिति वचनानि शुषाव शुशविथ शिश्वाय शिशविथ इति सन्ति। किल लक्षणस्य अवकाशः अत्र वर्तते शूनः शूनवान् इति। इह उभयं प्राप्नोति शिष्येति शिशु इत्यत्र। तेन श्वयति लक्षणं भवति विप्रषेधेन, अर्थात विप्रषेध अर्थात परत्वात् भवति। तात्पर्यं किमस्ति, अत्र विभाषा श्वे इत्यस्यापि प्राप्तिः वर्तते,
लिट्टभ्यासस्योभयेषाम् इत्यस्यापि प्राप्तिः वर्तते। परत्वात् तत्र लिट्टभ्यासस्योभयेषाम् इत्यस्य बाधकं भवति परत्वात् विभाषाश्वे इति सूत्रम् इति तात्पर्यमस्ति। कैयटः अपि तथैव प्रतिपादयति। लिटः कित्त्वाकित्त्वभेदेन द्वैविध्यात् उभयत्र विभाषेयं वर्तते। तत्र संप्रसारण पक्षे कृत संप्रसारणस्य द्विर्वचनात् नास्ति वक्तव्यं। संप्रसारण भाव पक्षे तु अभ्यासस्य लिट्यभ्यासस्योभयेषाम् इति संप्रसारणं प्राप्नोति। तां परत्वात् प्रवादश्वेर् विभाषाश्वेः इति लिटि विषये अत्र विकल्पेन संप्रसारणं भवति इत्यर्थः। एतस्य विषये भाष्यकारः अत्र कथयति अभ्यासलक्षणादपि तर्हि श्वयति लक्षणं भविष्यति विप्रच्छेदेन। यथा लिड् विषयकस्य अत्र तत्र परत्वात् बाधनं भवति, तथैव अभ्यासलक्षणादपि श्वयति लक्षणं भविष्यति विप्रच्छेदन। श्वयति लक्षणम् इत्युक्ते विभाषाश्वे इति सूत्रेण प्राप्तं यत् संप्रसारणं तद् भविष्यति विप्रतिषेधेन। अभ्यासलक्षणस्य अवकाशः अन्ये यजादः वचिष्वपि यजादीनां किति च सूत्रं वर्तते। याज उवाय इति। श्वयति लक्षणस्य अवकाशः परं धातुरूपं वर्तते। शुशुवतु शुशुभु शुशुविथ इति वर्तते। श्वयतेः अभ्यासस्य उभयं प्राप्नोति शिश्वीयुः इत्यत्र। अत्र श्वयति लक्षणं भविष्यति विप्रतिषेधः। श्वयति लक्षणं अभ्यास लक्षणं प्रवाद्य अत्र श्वयति लक्षणम् अर्थात् विभाषा श्वे इति प्राप्तं संप्रसारणं वैकल्पिकं विप्रतिषेधेन भवति। एवम् अत्र विचारः आयातः। अत्र एकः प्रश्नः भवति। कथं भूतः सः प्रश्नः? नैष युक्तः विप्रच्छेदः, अयं विप्रच्छेदः उचितः नास्ति। कथम् उचितः नास्ति? न हि श्वयते अभ्यासस्य अन्ये यजादयः अवकाशः। अर्थात् विभाषाश्वेः इति सूत्रस्य अन्यः अवकाशः तत्र अभ्यासस्य श्वयते अभ्यासस्य अन्ये यजादयः अवकाशाः न सन्ति। श्वयतेर्यजादिषु यः पाठः सः अनवकाशः, तस्य अनवकाशत्वात् अयुक्तः विप्रच्छेदः अत्र विप्रच्छेदः न भवितुमर्हति कश्चन वदति चेत् तस्मात् सुष्ठुच्यते श्वयतेर् लिट्टभ्यासलक्षण प्रतिषेधः। श्वयतेः लिट्टभ्यासलक्षणस्य अत्र प्रतिषेधः भवति। एवं रूपेण एतस्य विषये विचारः सञ्जातः। यतो हि समयः सञ्जातः। यद्यपि भवसम्प्रसारणाभ्यस्तस्य च इति सूत्रस्य व्याख्यानं करणीयमासीत्, किन्तु समयाभावात् अत्रैव विरम्यते। परदिने अनयोः सूत्रयोः व्याख्यानं भविता इत्येव उक्त्वा सर्वेभ्यः सर्वान् प्रणम्य विरमामि। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।